नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। गुरुभ्यो नमः। ओम आग्नेर्दाहिका शक्तिः रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। श्री गुरुभ्यो नमः। अद्य अक्त प्रत्ययस्य विषये पठित्वा वयम् अभ्यासं कुर्मः। एवमेव अक्तवतु प्रत्ययस्य प्रयोगं ज्ञास्यामः। क्षत्रि टानच प्रत्ययवत् अक्तक्तवतु प्रत्ययौ अपि कृत्संज्ञकौ अस्तः, किन्तु अक्त प्रत्ययस्य प्रयोगः अथ च अक्तवतु प्रत्ययस्य प्रयोगः भूतकाले भवति। भूतकाले अक्त प्रत्ययस्य एवञ्च अक्तवतु प्रत्ययस्य प्रयोगः भूतकाले। तत्रापि अक्तवतु प्रत्ययः कर्तरि वाच्ये भवति, कर्तरि अर्थे। अक्त प्रत्ययः कर्मणि अर्थे भावे चार्थे अक्त प्रत्ययस्य प्रयोगः भवति। अक्तवतु प्रत्ययस्य कस्मिन् अर्थे प्रयोगः? कर्तरि अर्थे। अक्त प्रत्ययस्य कर्मणि भावे चार्थे अक्त प्रत्ययस्य प्रयोगः भवति। सकर्मक धातुभ्यः अक्त प्रत्ययः कर्मणि अर्थे भवति, अकर्मक धातुभ्यः अक्त प्रत्ययः भावे अर्थे भवति। एवञ्च सकर्मक अकर्मक उभाभ्यां धातुभ्याम् अक्तवतु प्रत्ययः कर्तरि अर्थे भवति। एवं खलु? तर्हि यदा सकर्मकात् धातोः अकर्मकाद् वा धातोः अक्तवतु प्रत्ययः क्रियते तदा तस्य मूलं प्रातिपदिकं भवति। क्रि धातोः अक्तवतु प्रत्यये कृते मूलं प्रातिपदिकं भवति कृतवत्। किं भवति? कृतवत्। कृतवत् इत्यस्य पूर्ववत् भवत् शब्दवत् रूपं प्रचलति पुल्लिंगे, स्त्रीलिंगे नदी शब्दवत् रूपं प्रचलति, नपुंसकलिंगे जगत् शब्दवत् रूपं प्रचलति। एवं खलु? तर्हि आदौ अक्तवतु प्रत्ययान्त शब्दानां प्रयोगं करिष्यामः। तदनन्तरम् अक्त प्रत्ययस्य कर्तृवाच्ये अपि कथं प्रयोगः भवति
इति चिन्तयिष्यामः। प्रायः अक्त प्रत्ययान्त शब्दानां कुत्र प्रयोगः भवति? कर्मवाच्ये भाववाच्ये वा। मया पाठः पठ्यते इति कर्मणि भवति खलु, तस्य भूतकाले मया पाठः पठितः एवं खलु। तर्हि पठितः अयम् अक्त प्रत्ययान्त शब्दः अस्ति, तस्य कदा प्रयोगः? कर्मवाच्ये एव प्रयोगः। प्रायः कर्तृवाच्ये प्रयोगः न भवति इति वयं विचारयामः, किन्तु इदानीं पठित इति अक्त प्रत्ययान्त शब्दस्यापि कर्मणि कर्तृवाच्ये प्रयोगः भविष्यति। कथं भविष्यति इति अनुपदम् एव वयं चर्चयिष्यामः। इदानीं अक्तवतु प्रत्ययान्त शब्दानां प्रयोगं कुर्मः। क्री धातोः अक्तवतु प्रत्यये कृते कृतवत् इति मूलं प्रातिपदिकं भवति। तस्य पुल्लिङ्गे भावत् शब्दवत् रूपं प्रचलति। स्त्रीलिङ्गे कृतवती इति मूलं शब्दं भवति। उगितस्य इति सूत्रेण ङि प्रत्यये कृते कृतवती इति भवति। तस्यापि कृतवती शब्दस्य नदी शब्दवत् रूपम्। नपुंसकलिङ्गे कृतवत् इत्यस्य जगत् शब्दवत् रूपं प्रचलति एवं खलु। तर्हि इदानीं कृतवत् इति शब्दस्य पुल्लिङ्गे रूपं चालयन्तु। कृतवान्, कृतवान् इत्यस्य प्रयोगः सः कार्यं कृतवान् एवं खलु अस्ति। सः कार्यं कृतवान् अस्ति। तौ कः सन्ति, कः उक्तवान्? न, विचार्य वक्तव्यम् एवं खलु। यूयम् इति कर्तृपदम् अस्ति खलु, अतः यूयं कार्यं कृतवन्तः स्तः। अहं कर्मणि द्वितीयायां हिन्द्यां भाषायां कथं प्रयोगः भवति इति जानन्ति खलु। कार्य किए हुए छात्र को, यह छात्रः कार्यं कृतवान्, तादृशं छात्रम् अहं पश्यामि। कार्य किए हुए छात्र को मैं देखता हूं। पके हुए अन्न को पक्षी खाता है। पढ़े हुए ग्रंथ को अध्यापक पढ़ाता है। लिखे हुए पाठ को, क्षत्रि प्रत्यय भवति तदा लिखते हुए पाठ को, अक्तवतु प्रत्यय भवति तदा लिखे हुए। गए हुए छात्र को मैं देखता हूं। सोए हुए विद्यार्थी को वह जगाता। क्षत्रि प्रत्यय से प्रयोग भविष्यति तदा हिंद्याम कथम रूपम? सोते हुए छात्र को। अक्त प्रत्यय से अक्तवतु प्रत्यय से वा प्रयोग भविष्यति तदा सोए हुए छात्र को एवं खलु। तर्हि द्वितीया विभक्तौ कार्यं कृतवन्तं छात्रं सः। अस्तु, अग्रे। तौ
भवान् वदतु किं भविष्यति? पश्यतु। यूयं पश्यथ। हाँ त्रुटि कथं भवति भवताम् अद्य? न सर, इदानीं कार्यं कृतवान् इत्यस्यापि प्रथमपुरुषे, मध्यमपुरुषे, उत्तमपुरुषे प्रयोगः। एवं खलु? भवतां मुखे वाक्यानि आगच्छेयुः खलु? तर्हि कार्यं कृतवतः छात्रान् सः पश्यति, कार्यं कृतवतः छात्रान् तौ पश्यतः, ते पश्यन्ति। एवमेव पंचसु लकारेषु। अवगतवान्? तर्हि इदानीं लट् लकारे भवति चेत् तृतीयायां विभक्तौ लृट् लकारे, चतुर्थ्यां विभक्तौ विधिलिङ्ग् लकारे, पंचम्यां विभक्तौ लङ् लकारे, षष्ठ्यां विभक्तौ लृङ् लकारे, सप्तम्यां विभक्तौ लुट् लकारे भवतु। लोट् लकारे। अस्तु, तर्हि द्वितीया विभक्ति अस्ति लट् लकारः। वदतु। उत्तमपुरुषप्रयोगः। हाँ, कार्यं कृतवतः छात्रान्। भवन्तः बोर् भवन्ति किम्? वाक्यप्रयोगः यदा क्रियते तदा बोर् भवन्ति किम्? बोर् भवन्ति चेत् अग्रे अहं तत् पाठं पाठयिष्यामि। पाठम् इत्युक्ते थियोरी, किन्तु भवताम् अभ्यासः न स्यात् खलु वाक्यानां। सम्भाषण वर्गे पाठः न्यूनः स्यात्, भाषणम् अधिकं स्यात्, तदा मुखात् संस्कृतम् आगमिष्यति खलु। अन्यथा शत्रुप्रत्ययस्य विषये तु लटः शत्रुसानचो प्रथमाधिक समानाधिकरणे इति सूत्रं भवन्तः अपठन्, प्रयोगः न ज्ञातः आसीत् खलु। अतः सम्भाषण वर्गे प्रयोगः ज्ञातव्यः, वाक्यानि च ज्ञातव्यानि भवन्ति। एवं खलु? सम्भाषण वर्गे प्रकरणम् अथवा कश्चन ग्रन्थः न समापनीयः, श्रोतव्यं न भवति। सम्भाषण वर्गे अध्यापकः न्यूनं भाषते, अध्येता अधिकं भाषते। यतोहि तस्य अभ्यासः अपेक्षते खलु। यस्य संस्कृत संभाषणस्य अभ्यासः अपेक्षते तेन अधिकं भाषणीयं। तदा एव भवतां मुखात् संस्कृत वाक्यानि शुद्धानि निर्गच्छन्ति न वा इति अहं ज्ञातुं प्रभविष्यामि। अन्यथा तूष्णीं तिष्ठन्ति चेत् अहं यत् अपाठयं तद् भवन्तः ज्ञातवन्तो न वा इति मम ज्ञानं कथं भविष्यति? एवं खलु? अतः किञ्चित् वेगेन वाक्यानाम् अभ्यासं कुर्वन्तु। अद्य कालः न्यूनः वर्तते, भवद्भिरपि जलपानं करणीयम् अस्ति खलु। बहुनां बुभुक्षा इदानीं मुखे दृश्यते। नास्ति? मया दृश्यते बहुनां विद्यार्थिनां मुखे बुभुक्षा इदानीं न्यूना अस्ति, किन्तु आगता अस्ति। अतः वदन्तु, यथाशीघ्रं समापयन्तु, अतः अवकाशः भविष्यति। कार्यं कृतवतः छात्रान् अहं पश्यामि। कार्यं कृतवतः छात्रान् वयं पश्यामः। सः भवान् गच्छति। इदानीं सः सः इति कथनेन ध्वनिः एक एव ध्वनिः भवति खलु। सः सः, तर्हि यदा लिख्यते तदा तु भेदः ज्ञातुं शक्यते, किन्तु इदानीम् ऑनलाइन मध्येपि सन्ति खलु। तर्हि सः सः गच्छति इति कदाचित् ते अवगच्छेयुः। अतः भवान् गच्छति इति प्रयोगः भवति। किं किम्?
लट् लकारे एव भवतु। मम आशयः न अवगतवान्। तृतीयायां विभक्तौ यदा सह शब्द योगे तृतीया भवति खलु, तर्हि यदि प्रथम पुरुष एक वचन संज्ञकः सह इति शब्दः कर्तृतया योज्यते चेत् सह इति अव्यय शब्दस्य यद् उच्चारणं वर्तते तत्र यह ध्वनिः अस्ति, सह इति प्रथमान्तस्यैव सह एव ध्वनिः अस्ति। तर्हि यह नूतनः वर्तते सह स विसर्ग इति अलिखित्वा सह इत्यस्य अर्थः वह इति ज्ञास्यते। तस्मात् कार्यं कृतवता छात्रेण सह भवान् गच्छति। लट् लकारे भवतु अथवा लृट् लकारे भवतु, भवताम् इच्छा वर्तते कस्मिन् लकारे प्रयोगः करणीयः इति भवताम् इच्छा अस्ति, किन्तु प्रथम पुरुष मध्यम पुरुष उत्तम पुरुषेषु तस्यैव लकारस्य प्रयोगः भवतु। आग्रहः न वर्तते लट् लकारस्य लृट् लकारस्य लकार परिवर्तनं कृत्वा प्रयोगः करणीयः। कस्य लकारस्य कर्तुम् इच्छन्ति? लृट् लकारस्य भवतु। तर्हि कार्यं कृतवता छात्रेण भवान् सह भवान् गमिष्यति। कृतवता छात्रेण सह भवन्तः गमिष्यन्ति। कार्यं कृतवता छात्रेण सह त्वं गमिष्यसि। कार्यं कृतवता छात्रेण सह यूयं गमिष्यतः। कार्यं कृतवता छात्रेण सह यूयं गमिष्यतः। कार्यं कृतवता छात्रेण सह अहं गमिष्यामि। कृतवता छात्रेण सह आवां गमिष्यामः। कार्यं कृतवता छात्रेण सह वयं गमिष्यामः। सह भवान् गमिष्यति। कार्यं कृतवद्भ्यां छात्राभ्यां सह भवन्तौ गमिष्यतः। कार्यं कृतवद्भ्यां छात्राभ्यां सह भवन्तः गमिष्यन्ति। कार्यं कृतवद्भ्यां छात्राभ्यां सह त्वं गमिष्यसि। कार्यं कृतवद्भ्यां छात्राभ्यां सह यूयं गमिष्यतः। कार्यं कृतवद्भ्यां छात्राभ्यां सह अहं गमिष्यामि। कार्यं कृतवद्भ्यां छात्राभ्यां सह गमिष्यामः। कार्यं कृतवद्भ्यां छात्राभ्यां सह वयं गमिष्यामः। कार्यं कृतवद्भिः छात्रैः सह भवान् गमिष्यति। कार्यं कृतवद्भिः छात्रैः सह भवन्तौ गमिष्यतः। कार्यं कृतवद्भिः छात्रैः सह भवन्तः गमिष्यन्ति। कार्यं कृतवद्भिः छात्रैः सह त्वं गमिष्यसि। कार्यं कृतवद्भिः छात्रैः सह युवां गमिष्यतः। कार्यं कृतवद्भिः छात्रैः सह यूयं गमिष्यतः। कार्यं कृतवद्भिः छात्रैः सह अहं गमिष्यामि। कार्यं कृतवद्भिः छात्रैः सह आवां गमिष्यामः। कार्यं कृतवद्भिः छात्रैः सह वयं गमिष्यामः। कार्यं कृतवते छात्राय भवान् धनं ददातु।
ददातु तेन उक्तम। ददातु, ददताम, ददातु, ददताम, ददतु, देहि, दत्तम, दत्ता, ददानि, ददाम। हाँ, कृतवते छात्राय भवन्तः धनं ददतु। कार्यं कृतवते छात्राय त्वं धनं देहि। कार्यं कृतवते छात्राय युवां धनं दत्तम्। कार्यं कृतवते छात्राय यूयं दत्त, कार्यं कृतवते छात्राय अहं धनं ददामि। कार्यं कृतवते छात्राय ददाव। हाँ, कार्यं कृतवते छात्राय वयं धनं ददामः। कार्यं कार्यं कृतवत्यां छात्राभ्यां भवन्तौ धनं दत्ताम्। कार्यं कृतवत्यां छात्राभ्यां कृतवद्भ्यां छात्राभ्यां त्वं धनं देहि। कार्यं कृतवत्यां छात्राभ्यां युवाम, हाँ, दत्तम, देहि, दत्तम, दत्ता। हाँ, दत्तम। कार्यं कृतवद्भ्यां छात्राभ्यां यूयं धनं दत्तम्। कार्यं कृतवत्यां छात्राभ्यां अहं धनं ददामि। कार्यं कृतवद्भ्यां छात्राभ्यां आवां धनं ददामः। कार्यं कृतवत्यां छात्राभ्यां वयं धनं ददामः। कृतवद्भ्यः छात्रेभ्यः भवान् धनं ददातु। कार्यं कृतवत्यां छात्रेभ्यः कार्यं कृतवद्भ्यः छात्रेभ्यः भवन्तः धनं ददतु। कार्यं कृतवत्यां छात्रेभ्यः त्वं धनं देहि। कार्यं कृतवद्भ्यः छात्रेभ्यः युवां धनं दत्तम्। कार्यं कृतवत्यां छात्रेभ्यः कृतवद्भ्यः छात्रेभ्यः अहं धनं ददामि। कार्यं कृतवत्याः छात्रेभ्यः आवां धनं ददामः। कार्यं कृतवद्भ्यः छात्रेभ्यः वयं धनं ददामः। कार्यं कृतवतः छात्राः पुस्तकं पठामि, न पठे। हाँ, पठेत्। कार्यं कृतवतः छात्राः भवान् कार्यम इत्यस्य स्थाने अनुवादं कृतवतः। अनुवादं कृतवतः छात्राः भवान् पुस्तकं पठेत्। अनुवादं कृतवतः छात्राः भवन्तौ पुस्तकं पठेताम्। कार्यम् अनुवादं कृतवतः छात्राः भवन्तः पुस्तकं पठेयुः। अनुवादं कृतवतः छात्राः त्वं पुस्तकं पठेः। हाँ, कार्यं कृतवतः
पुस्तकं पठेतम् अनुवादं कृतवतः छात्रात् यूयं पुस्तकं पठेत अनुवादं कृतवतः पुस्तकं पठेयम् कृतवतः छात्रात् पुस्तकं पठेय अनुवादं कृतवत्यां छात्राभ्यां भवान् पुस्तकं पठेत् अनुवादं कृतवत्यां छात्राभ्यां भवन्तः पुस्तकं पठेयुः अनुवादं कृतवत्यां छात्राभ्यां युवां पुस्तकं पठेतम् अनुवादं कृतवत्यां छात्राभ्यां अहं पुस्तकं पठेयम् अनुवादं कृतवत्यां छात्राभ्यां आवां पुस्तकं पठेयम् अनुवादं कृतवत्यां छात्राभ्यां वयं पुस्तकं पठेम अनुवादं कृतवतां अनुवादं कृतवत्यः छात्रेभ्यः भवन्तौ पुस्तकं पठेयम् अनुवादं कृतवत्यः छात्रेभ्यः भवन्तः पुस्तकं पठेयुः अनुवादं कृतवत्यः छात्रेभ्यः पुस्तकं पठेः अनुवादं कृतवत्यः छात्रेभ्यः युवां पुस्तकं पठेत अनुवादं कृतवत्यः छात्रेभ्यः यूयं पुस्तकं पठेत अनुवादं कृतवत्यः छात्रेभ्यः अहं पुस्तकं पठेयम् अनुवादं कृतवत्यः छात्रेभ्यः आवां पुस्तकं पठेय अनुवादं कृतवत्यः छात्रेभ्यः वयं पुस्तकं पठेम भवतः छात्रस्य धनं भवान् पुस्तकं छात्रस्य पुस्तकं हाँ। भवान् कस्मिन् लकारे अपश्यत्। प्रयोक्तव्यमस्ति अपश्यत् अपश्यत् अस्तु अपश्यत् तो अनुवादं कृतवतः छात्रस्य एकं न एकं निवेदयामि अध्ययनकाले अभ्यासकाले वा सर्वदा तादृशं कर्म किमपि न करणीयं यस्य कर्मणः फलं न भवेत् न कुर्यान् निष्फलं कर्म न कुर्वीत वृथा चेष्टां वृथा चेष्टापि न करणीया तादृशं निष्फलं कर्म अपि न कर्तव्यम् भवतां जिज्ञासा स्यात् निष्फलं कर्म मया किं क्रियते अस्ति न वा कस्य कस्य अस्ति जिज्ञासा अत्र मम पादौ पश्यन्तु द्वित्राः छात्राः अध्ययनकाले एवं स्वपादं कंपयन्ति अस्य कर्मणः किमपि फलं न वर्तते अतः अध्ययनकाले एतादृशं कर्म आसन्दिकायाम् उपविश्य न करणीयम् कुतः किमर्थं न यतोहि आनन्दः आयाति खलु यस्य अभ्यासः भवति सः अपि करोति स्म मध्ये मध्ये अयमपि करोति स्म अहं दृष्टवान् मध्ये अयमपि करोति स्म
तर्हि किमर्थं न करणीयम् इति चेत् अस्माभिः भोजनं क्रियते खलु, तेन भोजनेन शक्तिः प्राप्यते, मानसिक शक्तिः प्राप्यते, अत्र पावर् भवति। यदा बहु कार्यं कुर्वन्ति चेत् सा शक्तिः नष्टा भवति, तदा भवन्तः कथयन्ति बहु अहं श्रान्तोऽस्मि, इदानीं किमपि कर्तुं न शक्नोमि। अथवा महान्तं श्रमं कृत्वा यदि कठिनं विषयम् अवगन्तुम् एषिष्यन्ति चेत् भवन्तः अवगन्तुं शक्ष्यन्ति। बहु धावं आदिनं अत्र अस्माकं विश्वविद्यालयस्य प्राङ्गणे भवन्तः धावन्ति, तदनन्तरम् आगत्य यदि अहं वक्ष्यामि इदानीं संस्कृतवाक्यानाम् अनुवादं कुरुष्व, तदा भवन्तः किं कथिष्यन्ति, आचार्य इदानीं महान् श्रान्तोऽस्मि, अतः कर्तुं न शक्नोमि, अहं विश्रामं कृत्वा आगमिष्यामि। कुतः एवं कथं वदति? यतोहि भवतां या ऊर्जा आसीत्, या शक्तिः आसीत्, सा शक्तिः कुत्र क्षीणा? धावने। अत्र वयम् अनुवादं कुर्मः तर्हि लैपटॉप कंप्यूटर मध्ये यदि बहु फंक्शन प्रचलति खलु, तदा बैटरी पावर शीघ्रं समाप्यते। तद्वदेव अस्माकं शरीरे इदं सीपीयू अस्ति, अत्र सीपीयू वर्तते, अत्रैव बैटरी अस्ति, ऊर्जा वर्तते, शक्तिः वर्तते। शरीरे यदि बहु फंक्शन भवति चेत् तस्याः ऊर्जायाः समाप्तिः शीघ्रं भविष्यति। तर्हि अत्र पश्यन्तु, यावत् पर्यन्तम् अस्माकं बुद्धिः कार्यं न कुर्यात् तावत् पर्यन्तम् एवं कर्तुं शक्यते। शरीरे सर्वाः अपि क्रियाः बुद्ध्या एव नियन्त्रिताः वर्तन्ते। यदि कस्यचित् विक्षिप्तस्य बुद्धिः अनियन्त्रिता भवति चेत् तस्य क्रियापि अनियन्त्रिता भवति। स स्वयमेव न ज्ञातुं प्रभवति यत् अहं किं करोमि। अतएव सः विक्षिप्तः कदाचित् रुदति, किन्तु अहं रुदन् अस्मि इति तस्य ज्ञानं न भवति। यतोहि तेन क्रियमाना रुदनक्रिया तदीय बुद्ध्या नियन्त्रिता न वर्तते। अतः तादृशं किमपि निष्फलं कर्म न करणीयम्। वर्गे प्रकोष्ठे वा अध्ययन काले यस्य कर्मणः किमपि फलं न भवेत्। अथवा वृथा चेष्टापि, वृथा चेष्टा ज्ञायते? वृथा चेष्टा किं न ज्ञायते? अहं पाठयन् अस्मि, एवं करोमि चेत् किं भवति? इयं चेष्टा वृथा चेष्टा वर्तते। यतोहि एवं अकृत्वापि अहं भवतः पाठयितुं शक्नोमि खलु। कश्चन उपविश्य एवं करोति, इयं चेष्टा वृथा चेष्टा वर्तते, अस्याः चेष्टायाः किमपि फलं न भवति। अतः वृथा चेष्टापि न करणीया, निष्फलं कर्म अपि न करणीयम्, पादौ न कम्पनीयौ। एवं खलु, पादकम्पनस्य किमपि फलं न वर्तते। इदम् अहं भवतां कृते कथयामि। तेन कः अनुभवः अत्र मया प्राप्तः? यः स्वकीयौ पादौ न कम्पयति सः सम्यक् वदति। अधुना सः सम्यक् वदति, सः सम्यक् वदति, अयं सम्यक् वदति, अयं सम्यक् वदति, सः सम्यक् वदति, किन्तु यस्य सः जानाति, परन्तु यस्य पादे कंपनं भवति, अयं ज्ञात्वापि जानाति स्म,
यूयं कृतवन्तः सन्तीति वाक्यम अशुद्धम अस्ति, एतेषां ज्ञानम अस्ति, हम सम्यक् जानामि, अस्ति न वा भवतां, किन्तु त्रुटिः कथं जाता? यतोहि मानसिकी या शक्ति वर्तते तस्याः शक्तेः वाक्य प्रयोगे एव विनियोगः नासीत्, पादकम्पनेऽपि विनियोगः आसीत्। तदेव एकदा सोऽपि सम्यक् न वदति, मध्ये न वदति स्म, किमर्थं? सः अपि स्वकीयं पादं कंपयति स्म। अतः यः सर्वं त्यक्त्वा केवलं स्वकीयां बुद्धिं वाक्य प्रयोगे एव नियोजितवान् अस्ति, सः सम्यक् वदति, तस्य त्रुटि न जायते। किन्तु यः अन्यत् अन्यत् अपि किमपि किमपि करोति, कदाचित् एवम् उपविशति, कदाचित् एवम् उपविशति, कदाचित् एवम् एवं करोति, सः सम्यक् न वदति। यतोहि तादृश चेष्टावतः तादृश चेष्टां कुर्वतः छात्रस्य बुद्धिः अनुवादे नियुक्ता न वर्तते। एवं खलु? अतः तादृशं कर्म किमपि न करणीयम्। अहमपि तु अत्र भवतां समक्षम् उपविष्टवान् अस्मि खलु, अन्यत्रापि वर्गं करोमि, छात्रान् पाठयामि, मम भवति पादयोः कम्पनं? किमर्थं न भवति? यतोहि मया यत् कर्म सम्पादनीयं तदेव कर्म सम्पादनीयम्। स्वकीयायाः बुद्धेः छात्रैः उच्यमानेषु वाक्येषु एव विनियोगः कर्तव्यः। छात्रैः उच्यमानानि वाक्यानि शुद्धानि वर्तन्ते न वा इत्यत्रैव बुद्धेः विनियोगः मया करणीयः वर्तते, अन्यत् मम किमपि कार्यं नास्ति। अतः यदि न एवं एवं कंपयन्ति चेत् भवतां शीघ्रातिशीघ्रं विकासः भविष्यति, अध्ययने भवतां चित्तं संलग्नं भविष्यति, शीघ्रातिशीघ्रम् उद्योगं प्राप्स्यन्ति, विषयान् अवगमिष्यन्ति, विद्वांसः भविष्यन्ति इति बुद्धेः सदुपयोगस्य अनेके लाभाः वर्तन्ते। एवं खलु? भवन्तः बालाः खलु, अतः बालानां बाल्यवसादपि चाञ्चल्यवसादपि काश्चन क्रियाः भवन्ति, ये छात्राः भविष्ये किमपि कर्तुम् इच्छन्ति, ते छात्राः एतादृशीं चेष्टां न कुर्युः। उन छात्रों को ऐसी चेष्टा नहीं करनी चाहिए। ते छात्राः एतादृशीं चेष्टां न कुर्युः। एवं खलु? तर्हि षष्ठी एकवचने कार्यं कृतवतः छात्रस्य पुस्तकं सः अपश्यत्। अग्रे कृतवतः छात्रस्य पुस्तकं तौ अपश्यताम्। कार्यं कृतवतः छात्रस्य पुस्तकं ते अपश्यन्। कार्यं कृतवतः छात्रस्य पुस्तकं त्वम् अपश्यः। कार्यं कृतवतः छात्रस्य पुस्तकं युवाम् अपश्यन्। युवाम्, पुनः एकवारं कार्यं कृतवतः छात्रस्य पुस्तकं युवाम् अपश्यन्। कृतवतः छात्रस्य पुस्तकं यूयम् अपश्यत। कार्यं कृतवतः छात्रस्य पुस्तकम् अहम् अपश्यम्। कार्यं कृतवतः छात्रस्य पुस्तकम् अहम् अपश्यामः। कार्यं कृतवतः
छात्रस्य पुस्तकं वयम् अपश्यामः कार्यं कृतवतोः छात्रयोः पुस्तकं भवान् अपश्यत कार्यं कृतवतोः छात्रयोः पुस्तकं भवन्तौ अपश्यताम् कार्यं कृतवतोः छात्रयोः पुस्तकं भवन्तः अपश्यन् कार्यं कृतवतोः छात्रयोः पुस्तकं त्वम् अपश्यतः कार्यं कृतवतोः छात्रयोः पुस्तकं युवाम् अपश्यतम् कार्यं कृतवतोः छात्रयोः पुस्तकं यूयम् अपश्यतः कार्यं कृतवतोः छात्रयोः पुस्तकम् अहम् अपश्यम् कार्यं कृतवतोः छात्रयोः पुस्तकम् आवाम् अपश्यामः कृतवतोः छात्रयोः पुस्तकं वयम् अपश्यामः कार्यं कृतवतां छात्राणां पुस्तकं सः अपश्यत् कार्यं कृतवतां छात्राणां पुस्तकं भवन्तौ अपश्यताम् कार्यं कृतवतां छात्राणां पुस्तकं भवन्तः अपश्यन् कार्यं कृतवतां छात्राणां पुस्तकं त्वम् अपश्यः कार्यं कृतवतां छात्राणां पुस्तकं युवाम् अपश्यतम् कृतवतां छात्राणां पुस्तकं यूयम् अपश्यत कार्यं कृतवतां छात्राणां पुस्तकम् अहम् अपश्यम् कृतवतां छात्राणां पुस्तकम् आवाम् अपश्यामः कार्यं कृतवतां छात्राणां पुस्तकं वयम् अपश्यामः गुणान् पश्यति अपश्यत् अद्रक्ष्यत् अद्रक्ष्यत् नृङ्लकारे अद्रक्ष्यत् अस्तु कार्यं कृतवती छात्रे भवन्तौ गुणान् अद्रक्ष्यताम् न नृङ्लकारे अद्रक्ष्यत् अद्रक्ष्यताम् अद्रक्ष्यन् अद्रक्ष्यतम् अद्रक्ष्यत अद्रक्ष्यम् अद्रक्ष्याव अद्रक्ष्य तर्हि छात्रे भवन्तौ गुणान् अपश्यताम् कृतवती छात्रे भवन्तः गुणान् अद्रक्ष्यन् कार्यं कृतवती छात्रे त्वं गुणान् अद्रक्ष्यः कृतवती छात्रे युवाम् गुणान् अद्रक्ष्यत् तम् कार्यं कृतवती छात्रे यूयम् गुणान् अरक्ष्यत कार्यं कृतवती छात्रे अहम् गुणान् अद्रक्ष्यम् कृतवती छात्रे वयम् गुणान् अद्रक्ष्यामः कार्यं कृतवत्योः छात्रयोः भवन्तौ गुणान् अद्रक्ष्यताम् कार्यं कृतवत्योः छात्रयोः कृतवतोः छात्रयोः त्वं गुणान् अद्रक्ष्यः कृतवतोः छात्रयोः
यूयं गुणान् अद्रक्ष्यत कार्यं कृतवतोः छात्रयोः अहं गुणान् अद्रक्ष्यम् कृतवतोः छात्रयोः आवां गुणान् अद्रक्ष्यत कार्यं कृतवतोः छात्रयोः वयं गुणान् अद्रक्ष्यामः कृतवत्सु छात्रेषु भवान् गुणान अदर्शयिष्यत् क्रियन्ते अदर्शयिष्यत् तर्हि अहम आकृष्टः अभविष्यम्। हिंदी अर्थः ज्ञातवान् न वा? कार्य किए हुए छात्रों में आप गुण दिखाते तो मैं आकृष्ट होता अथवा मैं प्रसन्न होता। एवं खलु तर्हि कार्यं कृतवत्सु छात्रेषु भवान् गुणान् अदर्शयिष्यत् तर्हि अहम् प्रसन्नः अभविष्यम्। कृतवत्सु छात्रेषु भवान् अदर्शयिष्यताम् अभविष्यम्। कृतवत्सु छात्रेषु भवन्तः गुणान् अदर्शयिष्यन् तर्हि अहं प्रसन्नः अभविष्यम्। कृतवत्सु छात्रेषु त्वं गुणान् अदर्शयिष्यः तर्हि अहं प्रसन्नः अभविष्यम्। कृतवत्सु छात्रेषु युवां गुणान् अदर्शयिष्यतम् तर्हि अहं प्रसन्नः अभविष्यम्। कार्यं कृतवत्सु छात्रेषु यूयां गुणान् अदर्शयिष्यः तर्हि अहं प्रसन्नः अभविष्यम्। कार्यं कृतवत्सु छात्रेषु अहं गुणान् अदर्शयिष्यम् तर्हि अहं प्रसन्नः अभविष्यम्। कार्यं कृतवत्सु छात्रेषु अहं गुणान् अदर्शयिष्यामः तर्हि आवाम प्रसन्नौ अभविष्यावः अभविष्यावः। अभविष्यामः। हाँ, कार्यं कृतवत्सु छात्रेषु गुणान् अदर्शयिष्यामः तर्हि वयं प्रसन्नाः अभविष्यामः। हाँ, पृच्छतु। हाँ, कार्यं कुर्वत्सु छात्रेषु पूर्वत्सु इति सत्री प्रत्यय कृतवत्सु कार्यं कृतवत्सु छात्रेषु अहं गुणान् दर्शयिष्यामि तर्हि अहं प्रसन्नः भविष्यम्। अभविष्यम्। कार्य हिंदी में क्या अर्थ है? हिंदिया कार्य कार्य किए हुए छात्रों में मैं गुण दिखाता तो मैं प्रसन्न होता। मैं ही दिखाता मैं ही होता। या मैं दिखा एवं भवति खलु। आपके कार्यों में मैं एक भी यदि अच्छाई दिखा पाता तो मुझे बहुत खुशी होती। एवं न उच्यते अस्तन अस्ति कश्चन। आपके कार्यों में मैं एक भी अगर अच्छाई बता पाता तो मुझे बहुत खुशी होती। तादृशं वाक्यं प्रयुज्यते न वा? अहं पाठयामि सर्वम अशुद्धम पाठितवान तदा भवान वदति। आपके पढ़ाई में मैं एक भी अगर कुछ अच्छा बता पाता तो मुझे बड़ी खुशी होती। सर्वम सर्वम भवद्भिः अशुद्धम पाठितम अतः मम प्रसन्नता न वर्तते। एवं खलु। अतः कार्यं कृतवत्सु छात्रेषु अहं गुणम् अदर्शयिष्यम्
तर्हि अहम प्रसन्नः अभविष्यम् एवं खलु ज्ञातवान्? ज्ञातवान्। हाँ। प्रथम वर्षीयाः के वर्तन्ते? सर्वे प्रथम वर्षीयाः। द्वितीय वर्षीयाः? अस्तु। प्रथम वर्षीयानां क्लेशः भवति किम्? अध्ययने संस्कृत संभाषणे वा प्रथम वर्षीयानां क्लेशः भवति। मम अनुवादान् भवन्तः अवगन्तुं न शक्नुवन्ति किम्? ना, मैं जो पढ़ा रहा हूं वो आपको, आप लोगों को, प्रथम वर्ष वाले को समझ में नहीं आता है? भवान् तो वदति न इत्युक्ते न गच्छति। तर्हि अक्त प्रत्ययस्य प्रयोगः जातः एवं अक्तवतु प्रत्ययस्य एवमेव अक्त प्रत्ययस्यापि प्रयोगः कर्तुं शक्यते। कथं कर्तृवाच्ये? विद्यालयं प्राप्तं छात्रम् अहं पश्यामि। विद्यालयं प्राप्तं छात्रम् अहं पश्यामि। प्राप्तम् इति कर्मणि प्रयोगः, किन्तु तस्य कर्तृवाच्येपि प्रयोगः जातः। विद्यालयं प्राप्तं छात्रम् अहं पश्यामि। पश्यामि इत्यत्र कर्तरि प्रयोगः वर्तते खलु, मि प्रत्ययः। तेन इदं वाच्यं कर्तृवाच्यं भवति कर्मवाच्यं वा? कर्तृवाच्येपि अक्त प्रत्ययान्त शब्दानां विशेषणतया प्रयोगं वयं कर्तुं शक्नुमः। एवं खलु? तर्हि तद् विषये श्वः विस्तरेण चर्चा भविष्यति। भवताम् इदानीं जलपानस्य कालः आगतः वर्तते। बुभुक्षितं न प्रतिभाति किंचित। बुभुक्षितं न, कथां जानन्ति भवन्तः? एकः गङ्गदत्तः आसीत्। गङ्गदत्तः इत्युक्ते मेढकः। तस्य मेढकस्य नाम गङ्गदत्तः आसीत्। मेढक न ज्ञायते? हाँ हाँ, किं किं? मण्डूकः ज्ञायते खलु? तस्य मण्डूकस्य नाम गङ्गदत्तः आसीत्। तस्य महती आकांक्षा आसीत् यत् सर्वे मां पश्येयुः, अहम् अन्यमुण्डकापेक्षया उत्कृष्टः स्याम् इति तस्य महती इच्छा आसीत्। तदा कूपे एकः सर्पः आसीत्। सः वृद्धः जातः आसीत्। कूपात् बहिः आगमने तस्य सर्पस्य सामर्थ्यं नासीत्। कूपे तु मण्डूकाः न्यूना जाताः, यतोहि स विशालकायः आसीत्, वृद्धः अपि आसीत्। प्रतिदिनं मण्डूकद्वयं भक्षयति स्म। तेन कूपे मण्डूकानां संख्या न्यूना जाता। तदा सः गङ्गदत्तः सर्पस्य पार्श्वे अगच्छत्। सः अकथयत्, अहं प्रतिदिनं 4 मण्डूकान् आनीय तुभ्यं दास्यामि, किन्तु स्व पृष्ठस्य उपरि माम् उपावेश्य वनेषु भ्रामय। अर्थं ज्ञातवान्? स सर्पः अकथयत् एवं। तदा कूपे गङ्गदत्तः अपि निवसति, एवञ्च सर्पः अपि निवसति स्म, किन्तु मण्डूकानां संख्या न्यूनः जातः चेत् इदानीं गङ्गदत्तः अपि स्वसजातीयान् मण्डूकान् आनेतुं न शक्नोति। मण्डूकाः एव न सन्ति, तर्हि गङ्गदत्तस्य कथनेनापि मण्डूकाः कुतः आगच्छेयुः? तदा मण्डूकानां संख्या न्यूना जाता। तदा सर्पः गङ्गदत्तम् एव भोक्तुम् उद्यतः। तदा गङ्गदत्तः कथयति, भो तव त्वया सह मम तु मैत्री वर्तते। अहं तु तुभ्यं मण्डूकान् ददामि, त्वं मामेव भक्षयसि, मामेव भोक्तुम् उद्यतोसि। तदा सर्पः कथयति, बुभुक्षितं न प्रतिभाति किंचित। अहं बुभुक्षितोऽस्मि, अतः इदानीं धर्माधर्मौ अहं न पश्यामि। बुभुक्षितं न प्रतिभाति किंचित।
एवं एवं यदा सर्पः अकथयत् तदा गंगदत्तः उत्प्लुत्य कूपात् बहिरागतः तदा गंगदत्तः वदति न गंगदत्तः पुनरेति कूपम। गंगदत्तः पुनः कूपम न एति। यदा स उत्प्लुत्य कूपात् बहिरागतः तदा सर्पः ज्ञातवान् इदानीं तु गंगदत्तम् अहं भोक्तुमपि न शक्नोमि, पुनः मैत्री अपि समाप्ता खलु। तदा सर्पः कथयति गंगदत्त आगच्छ आगच्छ, अहम् उपहासं करोमि स्म। तदा गंगदत्तः सर्पं कथयति न गंगदत्तः पुनरेति कूपम। तर्हि संस्कृत भाषायां हिंदी भाषायां यथा मुहावरा भवति खलु, तद्वत् संस्कृत भाषायामपि मुहावरा वर्तते। यदि कस्मिंश्चित् स्थाने भवतां क्लेशः भवतां कष्टं जातं चेत् तस्मिन् स्थाने न आगन्तव्यमस्ति इति वक्तव्यं वर्तते। तदा कीदृशं वाक्यं प्रयुज्यते? न गंगदत्तः पुनरेति कूपम। पुनः गंगदत्तः कूपम न एति इत्युक्ते गंगदत्त स्थानापन्नः अहम् अस्मिन् स्थाने पुनः नागमिष्यामि। अत्र तु महत् कष्टं वर्तते, कस्यचित् वचनस्य विश्वासः न भवति। इदानीं किं कथयति पश्चात् किमपि अन्यत् कथयिष्यति। अतः न गंगदत्तः पुनरेति कूपम। ज्ञातवान्? पंचतंत्रस्य इयं कथा वर्तते। पंचतंत्रे इयं कथा लिखिता अस्ति। ज्ञातवान्? अस्तु, प्रार्थनया वर्गस्य समाप्ति क्रियते। ओम शांति शांति शांति। हरि ओम। सत् श्री राम कृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।